begin with the first talk in the afternoon session by Dr. Ganesh Ishwar Bhat, and he will be speaking on here. It is a Sanskrit. It is going to be a Samskrita talk, and his topic is Vedānta Vedantartha Nirnaye Pūrvamīmāṃsa Ṣaḍdarśanas Anukulya Pratikulya Vicharaha. So basically the role and limitation of Pūrvamīmāṃsa in the context of Vedanta. So he will be delivering the talk in Samskrita, followed by a very short summary in his mother language. And then Dr. Shivsenani ji has kindly agreed to give a short English summary, 5-10 minute summary after this. So we are very grateful to Shivsenani ji to be with us, who has agreed to render into English several the Sanskrit talks today. Before I open the floor to Acharya, just a brief introduction. Dr. Ganesh Ishwar Bhat is the assistant professor in Advaita Vedanta at the Rashtriya Samskrita Sansthan in Rajiv Gandhi campus, Sringeri. He was born in Sirsi, North Kannada district, Karnataka, and completed his education at various institutions, including Karnataka Samskrita University, Karnataka State Open University, and Rashtriya Samskrita Vidyapith, Tirupati. He has completed his B.Ed at Rajiv Gandhi campus, Sringeri, and Dr. Bhat specializes especially in Advaita Vedanta, Sankhya, and Yoga philosophy and poetics. And he has been working at the Rashtriya Sanskrit Sansthan since 2005, guiding 3 research scholars in their research work. He has published a book and edited 7 others, and has written numerous research articles in Samskrita and Kannada language. He has received several awards and honors, including the Professor Hiranya Puraskar from Karnataka Samskrita University, Bangalore, and Dharmatma Dr. Vaidya Subramanya Award from Sringeri Jagadguru Sanatana Brahmavidyā Samiti, Chennai. He has also delivered lectures in several religious programs and participated in many Vakyartha Sabhas and Kavi Goshtis in different parts of the country. We are very fortunate to have you, Dr. Ganesh ji, for this session. Please go ahead with your session. Sadashivasamaramбhaṃ Shankaracharya Madhyamam Asmadacharya Paryantam Vande Guru Paramparam. Shri Gurubhyo Namaha. Dakshinamnaya Sringeri Sharada Pīఠādīśvarāṇāṃ Jagadgurūṇāṃ Shri Shri Bharati Tirtha Mahaswamināṃ Tat Karakamala Sanjātānaṃ Jagadguru Shri Vishekara Bharati Mahaswamināṃ Cha Charana Kamalayoho Sāṣṭāṅga Pranāmān Samarpayāmi. अत्र आभासीय व्यवस्था द्वारा उपस्थिताः सर्वे विद्वांसः श्रोतारः सन्तु मदीयाः प्रणामाः सर्वेभ्यः। अस्यां संगोष्ठ्यां मया अयं विषयः विवक्षितः वेदान्तार्थनिर्णये पूर्वमीमांसायाः अथवा पूर्वमीमांसा सिद्धान्तानाम् आनुकूल्य प्रातिकूल्य विचार। मीमांसा शास्त्रं किं वेदान्तार्थ निर्णयं प्रति उपकारकं वर्तते उत प्रतिकूलम् इति अत्र विचार्यते। प्रथमतः कोऽयं मीमांसा शब्दः, मीमांसा शब्दस्य अर्थः कः इति संक्षिप्य उच्यते। मान्बधशाम्भ्यो दीर्घश्चाभ्यासस्य इति एकं सूत्रमस्ति, पाणिनीयं सूत्रम्। तेन सूत्रेण सन् प्रत्ययः विहितः। अयं न इच्छार्थकः सन् प्रत्ययः, मानेर्जिज्ञासायाम् इति वार्तिकबलात् विचाररूपे अर्थे मीमांसा शब्दः प्रयुज्यते। तत्र च प्रसिद्धिबलात् वेदार्थ विचाररूपस्य शास्त्रस्य मीमांसा शास्त्रस्य मीमांसा इति यदा शब्दः प्रयुज्यते तदानीं पूजितविचारः इत्येव अर्थः
ज्ञातव्यः। यद्यपि मीमांसा शब्दः पूर्वमीमांसायाम् एवं उत्तरमीमांसायाम् उभयत्रापि प्रयुज्यते, किन्तु यथा माला इत्युक्तौ पुष्पमाला इत्येव अर्थः, तत्र पुष्पपदस्य अभावेपि सः अर्थः ज्ञायते। एवमेव पूर्वमीमांसा इत्यत्र पूर्वशब्दस्य अभावेपि केवलं मीमांसा शब्दः यत्र प्रयुक्तः तत्रापि पूर्वमीमांसा इत्येव अर्थः। यदि वेदान्तदर्शनम् इत्यर्थः वक्तव्यः तर्हि तदानीमेव उत्तरमीमांसा इति शब्दः प्रयोक्तव्यः। एवञ्च पूर्वमीमांसा शास्त्रम् इदं वेदस्य कर्मकाण्डगतानां वाक्यानाम् अर्थं विचार्य निर्णयं दर्शयति। वेदोऽखिलो धर्ममूलं चोदनालक्षणोऽर्थो धर्मः इत्यादि स्मृति सूत्राणि अत्र अस्माभिः स्मर्तव्यानि। मीमांसा शास्त्रं धर्मनिर्णयाय प्रवृत्तम्। अतः धर्मः वेदस्य कर्मकाण्डगतैः वाक्यैः बोध्यते। तत्र च विधिनिषेधादि भेदे सत्यपि विधेः प्राधान्यम्। अतएव चोदनालक्षणोऽर्थो धर्मः, चोदना विधिः इत्यर्थः। पूर्वमीमांसा शास्त्रमिदं धर्मं विचारयति। उत्तरमीमांसा शास्त्रे ब्रह्म विचार्यते। एवञ्च अनयोः पृथक् शास्त्रत्वं वर्तते। अनयोः विषयः भिन्नः। एकत्र धर्मः विषयः, अपरत्र ब्रह्म। फलमपि भिन्नं। धर्मविचारपूर्वकं धर्मज्ञानं प्राप्य यागादिरेव धर्मः इत्युक्तत्वात् यागादिकर्मानुष्ठानं विधत्ते श्रुतिः। अतः मीमांसाशास्त्रस्य इदं कार्यं कर्मकाण्डगतानां वाक्यानाम् अर्थविचारः तथैव निर्णयः। अत्रोक्ताः बहवः विषयाः उत्तरमीमांसादर्शने उपकारं तु जनयन्ति। केचन उभयत्रापि समानाः सिद्धान्ताः वर्तन्ते। अतः उत्तरमीमांसां प्रति उपयुक्ताः, उत्तरमीमांसाशास्त्रे अङ्गीकृताः केचन विषयाः अत्र मया प्रथमतः उच्यन्ते। वेदः स्वार्थबोधने प्रमाणान्तरं नापेक्षते। निरपेक्षत्वलक्षणं प्रामाण्यं वेदस्य वर्तते। इदं मीमांसाशास्त्रे सिद्धान्तितम् एकं प्रसिद्धं सूत्रं तत्र वर्तते। तेन सूत्रेण बहवः अर्थाः उक्ताः सन्ति। स च सूत्रविशेषः एवमस्ति: औत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः, तस्य ज्ञानमुपदेशः, औव्यतिरेकश्चार्थे अनुपलब्धे तत्प्रमाणं बादरायणस्य अनपेक्षत्वात् इति तत् मीमांसासूत्रम्। अत्र निरपेक्षत्वलक्षणं प्रामाण्यं वेदस्य उक्तम्। अन्ये च विषयाः उक्ताः, तत्र क्रमेण प्रविशामः। वेदस्य हि निरपेक्षं प्रामाण्यं रवेरिव रूपविषये इति शङ्करभगवत्पादैरुक्तम्। तथा च निरपेक्षत्वलक्षणं प्रामाण्यं वर्तते। इदम् उभयत्र समानम्। प्रमाणान्तरस्य अपेक्षा कुतो नास्ति? लोके कदाचित् एकेन पुरुषेण एकं वाक्यम् उच्चार्यते चेत् तत् प्रमाणं न वा इति प्रमाणान्तरसंवादः अपेक्षते। तथा मीमांसाशास्त्रे इदं सिद्धान्तितम्। एवं प्रमाणान्तरसंवादः नापेक्षितः वेदे, वेदस्य अपौरुषेयत्वात्। वेदः अपौरुषेयः। पूर्वमीमांसायाम् इदं सिद्धान्तितम् औत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः इति इदानीं सूत्रं दर्शितम्। शब्दार्थयोः सम्बन्धः औत्पत्तिकः। औत्पत्तिकः स्वाभाविकः नित्यः इत्यर्थः। शब्दार्थसम्बन्धः नित्यः। केनचित् पुरुषेण अस्य शब्दस्य अयमर्थो भवतु,
अस्य अर्थस्य वाचकतया अयं शब्दः भवतु इति निर्देशः न कृतः। अतः अपौरुषेयत्वं वेदानां, किन्तु अपौरुषेयत्वं नाम किम् इत्यत्र कश्चन भेदः वर्तते पूर्वोत्तरमीमांसयोः। पूर्वमीमांसायाम् अपौरुषेयत्वं वक्तुं शक्यं, तत्र परमात्मनः अथवा ईश्वरस्य प्रतिपादनं नास्ति, किञ्च सः परमात्मा इदं जगत् सृजति, अस्य जगतः सृष्टि स्थितिप्रलयाः सन्ति इत्येतत् तैः नाङ्गीकृतम्। अतः सर्वदा अयं प्रपञ्चः एवमेव वर्तते, न कदाचित् अनीदृशं जगत् इति प्रसिद्धं वाक्यं। तेषां रीत्या पुरुषकर्तृकत्वं वेदानां नास्ति, तादृशः पुरुषः नैव वर्तते। किन्तु वेदान्तरीत्या विचार्यमाणे वेदाः अपौरुषेयाः इति तु सत्यमेव, किन्तु अपौरुषेयत्वं नाम किम् इत्यपि विचारणीयं भवति। अपौरुषेयत्वं नाम केवलं पुरुषेण उच्चार्यमाणत्वं, पुरुषकर्तृकत्वम् इत्येव न। पौरुषेयत्वं नाम पुरुषेण उच्चार्यमाणत्वम् अथवा पुरुषकर्तृकत्वम् इति व्याख्या न, किन्तु सजातीयोच्चारण अनपेक्षोच्चारण विषयत्वं पौरुषेयत्वम् इति लक्षणं प्रणीतम्। अर्थात् यदि कश्चित् ग्रन्थः विरच्यते तदानीं तत् सजातीयः ग्रन्थविशेषः पूर्वतनः न अपेक्षते। स्वयमेव ग्रन्थकारः स्वाभिप्रेतम् अर्थं स्वभाषया लिखति, वदति अथवा रचयति, तदा तत् पौरुषेयम्। किन्तु यदा परमात्मा वेदं रचयति तदानीं सः गतकल्पीयं वेदम् अनुसृत्यैव रचयति। तत्र पदतः, वर्णतः, स्वरतः केनापि रूपेण भेदो नास्ति। अतः अत्र सजातीय उच्चारणस्य अपेक्षा वर्तते। तथा च अनपेक्षोच्चारण विषयत्वं पौरुषेयत्वं नास्ति इति वेदः अपौरुषेयः इति वेदान्तिभिः उच्यते। अपौरुषेयत्वं तु उभयोः समानम्। एवं शब्दार्थयोः सम्बन्धः नित्यः इत्यपि सम्मतमेव। तत्र नित्यत्वं कीदृशम्, अपेक्षिकं वा पारमार्थिकं वा, तत्र मतभेदः भवतु, किन्तु शब्दार्थसम्बन्धः नित्यः। अनन्तरं प्रमाणम् इति यदा उच्यते अस्माभिः, प्रमाणस्य लक्षणमपि अनधिगत अबाधितार्थ विषयकं यज्ञानं तदेव प्रमा तज्जनकं प्रमाणम् इत्यपि उभयत्रापि समानमेव। अर्थे अनुपलब्धे इति सूत्रघटकं पदम् इमम् अर्थं वदति। पुनश्च वेदस्य सर्वात्मना प्रामाण्यात् तज्जनितस्य ज्ञानस्य भ्रमत्वं नास्त्येव। बाधकं ज्ञानमस्ति चेत् पूर्वोत्पन्नं ज्ञानं भ्रमः स्यात्, तत्तु नास्ति। इदं सर्वं समानं वर्तते। एवं पूर्वमीमांसायां केचन न्यायाः उच्यन्ते, तेऽपि उत्तरमीमांसायां तथैव स्वीक्रियन्ते। तथा अनुकूलाः न्यायाः सन्ति। केचन प्रमेयविशेषाः अपि तथैव सन्ति। यथा अस्माभिः शब्दस्य स्वरूपं यदा विचार्यते तदानीं कः शब्दः इति चेत् ध्वनिः शब्दः इति आपाततः प्रतीयते। ध्वनेः अनित्यत्वात् सः शब्दः भवितुं नार्हति। तर्हि कः शब्दः इति चेत् स्फोटः शब्दः इत्युच्यते वैयाकरणैः। किन्तु मीमांसकैः वर्णा एव तु शब्दः इति स्वीकृतः। वर्णा एव तु शब्द इति भगवान् उपवर्षः इति वर्तते। शाङ्करभाष्ये इदं वाक्यम् उपलभ्यते। भगवान् उपवर्षः, यः प्राचीनः मीमांसकः, यस्य ग्रन्थः इदानीं नोपलभ्यते, किन्तु उद्धरणं तत्र तत्र क्रियते, सः उपवर्षाचार्यः वर्णा एव शब्दः इति वदति। अतः वेदान्तदर्शनेऽपि शब्दो नाम वर्णाः, तदतिरिक्तः स्फोटः इति कोऽपि नास्ति। वर्णैरेव अर्थप्रत्यायन संभवे, किं स्फोटेन इति वेदान्ते स्वीकृतम्।
वस्तुतः भगवान् उपवर्षः इति यस्य उल्लेखः इदानीं कृतः स च न केवलं मीमांसकः अपि तु वेदान्ती अपि। सः पूर्वोत्तरमीमांसयोः सीमानं जानाति। अतः यद् मीमांसायां वक्तव्यं पूर्वतन्त्रे वक्तव्यं तदेव तत्र उक्तम्। वेदान्ते विद्यमानं सर्वं पूर्वमीमांसायाम् आनीय परस्परं मिश्रणं कृत्वा कोऽपि विषयः तेन नोक्तः। विशिष्य आत्मविचारः यदा प्रसक्तः तदानीं शारीरके वक्ष्यामः इति उपवर्षाचार्याणां वचनम्। शरीरातिरिक्तः आत्मा कश्चन वर्तते, स एव यागादि कर्म कृत्वा पश्चात् स्वर्गादि फलम् अनुभवति। तस्य स्वरूपं किम् इति विशेष जिज्ञासायां तत्र तैः विवरणं न क्रियते, किन्तु शारीरके वक्ष्यामः। एतदर्थम् अर्थात् आत्मस्वरूप प्रतिपादनायैव वेदान्तशास्त्रं वर्तते, अतः तत्र आत्मस्वरूपं विचार्यते। एवञ्च मीमांसायां धर्मः विचार्यते। आत्मा तत्र नैव विचारितः इति न, किन्तु आत्मस्वरूप प्रतिपादनाय एव खलु उपनिषदः वर्तन्ते। तस्मात् वेदान्तिनः मीमांसा न्यायानपि स्वीकृत्य वेदान्तार्थं निरूपयन्ति। तत्र मीमांसा न्यायानाम् अवश्यम् उपादेयता भवति। बहवो हि न्यायाः वस्तुतः मीमांसाशास्त्रम् अनया दृष्ट्या परिशील्यमाने न्यायशास्त्रं तत्। प्रत्येकस्मिन्नपि अधिकरणे एकैकः न्यायः उत्पाद्यते। वेदान्तशास्त्रेपि तथैव एकैकः न्यायः उत्पाद्यते। अत एव शारीरकभाष्यस्य विवरणाचार्याणाम् एकं व्याख्यानं वर्तते, तस्य नाम शारीरकन्यायसङ्ग्रहः। अत्रापि एकैकस्मिन् अधिकरणे एकैकः न्यायः उत्पाद्यते। ये च प्रसिद्धाः न्यायाः पूर्वमीमांसायां ते अत्र महान्तम् उपकारं कुर्वन्ति। तत्र प्रसिद्धम् एकं मया अहं वक्तुम् इच्छामि, अपच्छेदन्यायः इति। कोऽयम् अपच्छेदन्यायः इत्युक्तौ यज्ञशालातः निर्गच्छतां ऋत्विजां मध्ये यत्र परस्परम् एकस्य कच्छम् अन्यः गृहीत्वा पृष्ठतः गच्छेदिति नियमः अस्ति, तत्र यदि कदाचित् विच्छेदो भवति प्रायश्चित्तं तत्र विहितम्। यद्युद्गाता अपच्छिद्येत अदक्षिणं तं यज्ञम् इष्ट्वा तेन पुनर्यजेत। उद्गाता इति कश्चन ऋत्विक्, तस्य कच्छग्रहणे यदि विच्छेदो भवति तर्हि पुनः अदक्षिणाकं यागं कृत्वा दक्षिणां विना तं यागं समाप्य पुनः यागः कर्तव्यः। यदि प्रतिहर्ता इति अन्यः ऋत्विक्, तस्य कच्छस्य यदि विच्छेदो भवति तर्हि सर्वस्वं दद्यात्, सर्वस्वदक्षिणाकं यागं कुर्यात् इति वर्तते। एवं प्रायश्चित्ते विहिते सति अयं प्रश्नः भवति, यद्युभयं जातं तदानीं किं कुर्मः? अर्थात् उद्गात्रपच्छेदनिमित्तकम् एकं प्रायश्चित्तम् अनुष्ठेयं जातं, तत्र दक्षिणा इव नास्ति। प्रतिहर्त्रपच्छेदनिमित्तकम् अन्यत् प्रायश्चित्तं वर्तते, तत्र तु सर्वस्वमपि दक्षिणा। अनयोश्च परस्परं विरोधात् किं कर्तव्यं, किं प्रायश्चित्तम् अनुष्ठेयम् इति विचार्य पूर्वमीमांसायामेव निर्णीतं। तत्र पर अपच्छेदनिमित्तकं प्रायश्चित्तम् अनुष्ठेयम्। इदमपि तत्र उच्यते, पूर्वं परमबाधित्वा पूर्वं परमजातत्वादबाधित्वैव जायते, परस्यानं यथोत्पादात् नाद्याबाधेन सम्भवः। अस्य अयमर्थः, पूर्वं काचित् बुद्धिर्जायते यथा उक्तरीत्या उद्गात्तरपच्छेद निमित्तकं प्रायश्चित्तम् अनुष्ठेयमिति। अतः परं कीदृशं वा भवतु परस्य बाधोऽपि तदानीं नापेक्षितः। किन्तु यदा परं तद्विरुद्ध
प्रतिहर्त्रपच्छेदनिमित्तकं प्रायश्चित्तम् अनुष्ठेयं तदा यदि तया बुद्ध्या प्रतिहर्त्रपच्छेदनिमित्तक प्रायश्चित्त अनुष्ठान बुद्ध्या पूर्वोत्पन्ना बुद्धिर्न बाध्येत तर्हि तस्याः बुद्धेः उत्पत्तिरेव न स्यात्। अतः पश्चाज्जायमाना बुद्धिः पूर्वं या बुद्धिर्जाता आसीत् तस्याः बाधाम् अवश्यं करोति, अन्यथा तस्याः उत्पत्तिरेव न स्यात्। अयं न्यायः वेदान्ते श्रुतेः प्राबल्यनिरूपणावसरे प्रयुज्यते। कथमित्युक्तौ प्रपञ्चः मिथ्या इति वेदान्तसिद्धान्तः तत्र प्रत्यक्षादिप्रमाणेन सन्घटः इत्येवं प्रपञ्चस्य सत्यत्वम् अवगम्यते, किन्तु श्रुत्या नेह नास्ति किञ्चन इति प्रपञ्चस्य मिथ्यात्वं बोध्यते। तर्हि किं श्रुत्युक्तरीत्या प्रपञ्चस्य मिथ्यात्वं स्वीकर्तव्यम् उत प्रत्यक्षादिप्रमाण सिद्धं सत्यत्वं तथैव अङ्गीकर्तव्यम् इति जिज्ञासायां परस्य प्राबल्यमुक्तम् अपच्छेदन्यायं स्वीकृत्य। यथा शुक्तौ रजतभ्रमानन्तरं प्रथमम् इदं रजतम् इति ज्ञानं जातं चेदपि पश्चात् नेदं रजतम् इति ज्ञानेन पूर्वोत्पन्नं रजतं रजतज्ञानं वा उभयं बाध्यते। तद्वदेव पश्चात् प्रवर्तमानया श्रुत्या प्रपञ्चस्य मिथ्यात्वं बोधयन्त्या प्रपञ्चसत्यत्वग्राहक प्रमाणानां बाधा परस्य प्राबल्यम्। अनन्तरम् अन्यः कश्चन प्रसिद्धः न्यायः यथा फलवत्सन्निधौ अफलं तदङ्कम् इति मीमांसायां प्रसिद्धम्। यत्र प्रधानस्य फलं श्रुतं वर्तते कस्यचित् कर्मणः तत्सन्निधौ अङ्गभूताः यागाः अथवा अङ्गभूतानि कर्माणि अन्यानि पठितानि चेत् तेषां कर्मणां पृथक् फलं न भवति। यत् प्रधानस्य फलं तदेव अङ्गकर्मणामपि फलं पृथक् फलं नास्ति। फलवत् सन्निधौ अफलं तदङ्गम्। फलवतः प्रधानस्य सन्निधौ यत् अङ्गस्य फलं श्रूयते तत् अफलं, नाम तत्रैव श्रूयमाणं फलं तस्य न। द्रव्यसंस्कारकर्मसु फलश्रुतिः अर्थवादः स्यादित्युक्तरीत्या स तु अर्थवादो भवति। वेदान्ते अस्य न्यायस्य कथमुपयोगः इत्युक्तौ अनेकत्र उपनिषत्सु ब्रह्मणः जगत्कारणत्वं श्रूयते। तत्र जगत् सृष्टिज्ञानेन किं प्राप्तव्यं वर्तते इति विचार्यमाणे प्रपञ्चः ब्रह्मणः उत्पद्यते, इदं प्रथमम् इदम् अनन्तरम् इत्येवं सृज्यमानस्य प्रपञ्चस्य अथवा सृष्टेः सृष्टिक्रमस्य वा ज्ञानेन न स्वातन्त्र्येण किमपि फलं जायते। किन्तु फलं कस्य भवति? यस्मादयं प्रपञ्चः उत्पद्यते तस्य ब्रह्मणः ज्ञानेन पुरुषार्थः मोक्षः प्राप्यते। ब्रह्मविदाप्नोति परम् इति अतएव फलं श्रुतं। पश्चात् सृष्टिवाक्यैः आत्मन आकाशसम्भूतः इत्यादि वाक्यैः जगत् सृष्टिः वर्ण्यते। तत्र जगत् सृष्टिज्ञानस्य पृथक् प्रयोजनं नास्ति, किन्तु उत्पन्नस्य प्रपञ्चस्य स्व उपादानभूतात् ब्रह्मणः अन्यत्र अवस्थान असम्भवात् ब्रह्मण्येव प्रपञ्चः वर्तते। पुनः अग्रे विचार्यमाणे ब्रह्मण्यपि प्रपञ्चो नास्ति। तर्हि निर्विशेषम् अद्वैतं ब्रह्म सिद्ध्यति। एवं रीत्या सृष्टिवाक्यानां विनियोगः भवति। एवम् अनेके न्यायाः श्रुतिस्मृत्योर्विरोधे यदि स्मृतिः श्रुत्या न विरुध्यते तदानीमेव प्रमाणम्, श्रुतिविरुद्धा चेत् स्मृतिः अप्रमाणम् इति पूर्वमीमांसायाम् उक्तं, तथैव वेदान्तेऽपि स्वीकृतम्। किन्तु एवं साम्ये सत्यपि क्वचित् विषयेषु मोक्षः यः परमपुरुषार्थः कथं लभ्यते इति विचार्यमाणे मोक्षस्य
ಸಾಧನಂತು ಬ್ರಹ್ಮಾತ್ಮೈಕ್ಯ ಜ್ಞಾನಮೇವ ತಮೇವ ವಿದಿತ್ವಾತಿ ಮೃತ್ಯುಮೇತಿ ನಾನ್ಯಃ ಪಂಥಾ ವಿದ್ಯತೆ ಯನಾಯ ಇತಿ ಪ್ರಸಿದ್ಧ ಶ್ವೇತಾಶ್ವತರೋಪನಿಷತ್ ಶ್ರುತಿ. ಆತ್ಮಜ್ಞಾನಂ ವಿನಾ ಅನ್ಯತ್ ಕಿಮಪಿ ನಾಪೇಕ್ಷಿತ ಮೋಕ್ಷ ಪ್ರಾಪ್ತಿ. ಅಯಂ ವೇದಾಂತ ಸಿದ್ಧಾಂತಃ. ಅಸ್ಯ ಆತ್ಮಜ್ಞಾನಸ್ಯ ಪ್ರಾಪ್ತಯೇ ಶ್ರವಣಾದಿ ಸಾಧನಾನಿ ಅನುಷ್ಠೇಯಾನಿ. ತೇಷಾಂಚ ಶ್ರವಣಾದಿ ಸಾಧನಾನಾಂ ಅನುಷ್ಠಾನಾಯ ಸನ್ಯಾಸಃ ಇತಿ ಆಶ್ರಮಃ ಅಪೇಕ್ಷಿತಃ. ಏತತ್ ಸರ್ವಂ ಮೀಮಾಂಸಕಾನಾಂ ನ ಸಮ್ಮತಂ. ತೇಷಾಂ ಮತೆ ಸನ್ಯಾಸಃ ಇತಿ ಪೃಥಕ್ ನಾಸ್ತಿ. ಸನ್ಯಾಸ ವಿಧಾಯಕಂ ವಾಕ್ಯಂತು ಅರ್ಥವಾದಃ ಅಥವಾ ಉಪನಿಷದಃ ಸರ್ವಾಃ ಅಪಿ ಅರ್ಥವಾದ ರೀತ್ಯಾ ಸ್ವೀಕರ್ತವ್ಯಾಃ. ತತ್ರ ಕಿಮಪಿ ಕರ್ಮ ನ ವಿಧೀಯತೆ. ತರ್ಹಿ ಉಪನಿಷದ್ವಾಕ್ಯಾನಿ ಪೃಥಗ್ ನ ವಿಚಾರಣೀಯಾನಿ ಅರ್ಥವಾದ ತುಲ್ಯಾನಿ ತಾನಿ. ಮೋಕ್ಷಃ ಇತಿ ಪುರುಷಾರ್ಥಃ ಯಃ ವರ್ತತೆ ಸೋಪಿ ಪ್ರಕಾರಾಂತರೇಣ ಸಿದ್ಧ್ಯತಿ. ಪ್ರಕಾರಾಂತರೇಣ ಇತ್ಯುಕ್ತೌ ತತ್ರಾಪಿ ಅನೇಕೆ ಪಕ್ಷಾಃ ಸಂತಿ. ಆತ್ಮೋಪಾಸನೆಯಾ ಸಿದ್ಧ್ಯತಿ, ಕರ್ಮಾಭಾವಾದೇವ ಮೋಕ್ಷಃ ಸಿದ್ಧ್ಯತಿ, ಜ್ಞಾನಕರ್ಮ ಸಮುಚ್ಚಯಾತ್ ಸಿದ್ಧ್ಯತಿ ಇತ್ಯೇವಂ ಪಕ್ಷಃ. किन्तु वेदान्ते इदं सर्वं निराकृतम्. केवलम् आत्मज्ञानम् एकमेव मोक्षस्य साधनम् इति वेदान्त सिद्धान्तः. अतः श्री शंकर भगवत्पादाः तत्र तत्र ज्ञानकर्म समुच्चयवादं वा अथवा यः वादः उपनिषत् प्रतिकूलः तस्य वादस्य खण्डनं कुर्वन्ति. तथा च वेदांतार्थ निर्णये मीमांसा न्यायानाम् उपयोगः अस्ति. कर्मकाण्डगत वाक्यैः कर्म प्रतिपाद्यते तच्च कर्म अनुष्ठेयम् इत्यपि अस्त्येव. मोक्षरूपः पुरुषार्थस्तु ज्ञानात् तच्च ज्ञानं वेदांत प्रतिपाद्य ब्रह्मज्ञानम् इति वेदान्तिनाम् अयम् आशयः. समयः इदानीं समाप्यमानः अस्ति. कैश्चित् वाक्यैः कन्नड भाषया मया उक्तस्य विषयस्य सारः उच्यते. ಪೂರ್ವಮೀಮಾಂಸಾ ಶಾಸ್ತ್ರ, ಉತ್ತರ ಮೀಮಾಂಸಾ ಶಾಸ್ತ್ರ ಅಂತ ಎರಡು ಶಾಸ್ತ್ರಗಳು ನಮ್ಮ ಭಾರತೀಯ ಧರ್ಮ ಸಂಸ್ಕೃತಿಯನ್ನ ಬಹಳ ಬಲಿಷ್ಠವಾಗಿ ನಿರೂಪಿಸಿ ಇವತ್ತಿನವರೆಗೂ ಅದರ ಮಹತ್ವವನ್ನು ಸಾರಿವೆ. ಅದರಲ್ಲಿ ಪೂರ್ವಮೀಮಾಂಸಾ ಶಾಸ್ತ್ರ ಅದು ಕರ್ಮವನ್ನ ಅಂದ್ರೆ ಯಾಗ, ಹೋಮ, ದಾನ, ಕರ್ಮಗಳನ್ನು ಹೇಗೆ ಮಾಡಬೇಕು ಅನ್ನೋದನ್ನ ಬಹಳ ಚೆನ್ನಾಗಿ ನಿರೂಪಣೆ ಮಾಡಿದೆ. ಈ ಪೂರ್ವಮೀಮಾಂಸಾ ಶಾಸ್ತ್ರದಲ್ಲಿ ಹೇಳಿದ ಅನೇಕ ವಿಷಯಗಳು ವೇದಾಂತ ದರ್ಶನಕ್ಕೂ ಸಮ್ಮತವಾಗಿವೆ. ವೇದವು ಅಪೌರುಷೇಯ, ವೇದವು ತನ್ನ ಅರ್ಥವನ್ನ ಸ್ವಯಂ ತಾನೇ ಮಾಡ್ತದೆ, ಬೇರೆಯೊಂದರ ಅಪೇಕ್ಷೆ ಅದಕ್ಕೆ ಇಲ್ಲ. ಇಂತಹ ವಿಚಾರಗಳು ವೇದಾಂತ ಶಾಸ್ತ್ರದಲ್ಲಿಯೂ ಸಮ್ಮತವೇ. ಆದರೆ ಕರ್ಮಾನುಷ್ಠಾನಕ್ಕೆ ಹೇಗೆ ಕರ್ಮಕಾಂಡದಲ್ಲಿರುವಂತಹ ವಾಕ್ಯಗಳು ಪ್ರಮಾಣವಾಗಿವೆಯೋ ಹಾಗೆಯೇ ಬ್ರಹ್ಮಜ್ಞಾನಕ್ಕೆ ವೇದಾಂತ ವಾಕ್ಯಗಳೇ ಪ್ರಮಾಣ. ಬ್ರಹ್ಮ ಅಂದ್ರೆ ಏನು, ಅದರ ಜ್ಞಾನ ಹೇಗಾಗ್ತದೆ, ಆ ಬ್ರಹ್ಮಜ್ಞಾನದಿಂದ ಮಾತ್ರ ಯಾಕೆ ಮೋಕ್ಷ ಸಾಧ್ಯ ಇತ್ಯಾದಿ ವಿಷಯಗಳು ವೇದಾಂತ ಶಾಸ್ತ್ರದಲ್ಲಿ ಮಾತ್ರ ಪ್ರತಿಪಾದಿತವಾಗಿವೆ. ಈ ವಿಚಾರದಲ್ಲಿ ಮೀಮಾಂಸಾ ವಿಷಯವನ್ನ ನಾವು ತೆಗೆದುಕೊಳ್ಳಲಿಕ್ಕೆ ಸಾಧ್ಯ ಇಲ್ಲ. ಮೋಕ್ಷ ಅಂದ್ರೆ ಏನು, ಮೋಕ್ಷಕ್ಕೆ ಕರ್ಮವೂ ಬೇಕೆ, ಜ್ಞಾನದ ಒಟ್ಟಿಗೆ ಕರ್ಮ ಬೇಕೆ, ಅಥವಾ ಈ ಜ್ಞಾನ ಕರ್ಮಗಳ ಸಮುಚ್ಚಯ ಬೇಕೆ, ಇಂತಹ ವಿಚಾರಗಳು ಬಂದಾಗ ಮೀಮಾಂಸಕರು ಹೇಳುವಂತಹ ವಿಷಯವನ್ನ ವೇದಾಂತದಲ್ಲಿ ತೆಗೆದುಕೊಳ್ಳುವಂತೆ ಇಲ್ಲ. ಅದಕ್ಕಾಗಿ ಕರ್ಮ ಅಂದ ತಕ್ಷಣ ಪೂರ್ವಮೀಮಾಂಸಾ, ಬ್ರಹ್ಮ ಅಂದ ತಕ್ಷಣ ಉತ್ತರ ಮೀಮಾಂಸಾ, ಉತ್ತರ ಮೀಮಾಂಸಾದಲ್ಲಿ ಉಪನಿಷದ್ ವಾಕ್ಯಗಳ ಅರ್ಥವನ್ನ ಬಹಳ ಚೆನ್ನಾಗಿ ಯುಕ್ತಿಪೂರ್ವಕವಾಗಿ ಶ್ರೀ ಶಂಕರ ಭಗವತ್ಪಾದರು ನಿರ್ಣಯ ಮಾಡಿದ್ದಾರೆ. ಅದಕ್ಕಾಗಿ ಪೂರ್ವಮೀಮಾಂಸೋಕ್ತವಾದ ರೀತಿಯಲ್ಲಿ ವೇದಾರ್ಥವನ್ನು ವಿಚಾರ ಮಾಡಬೇಕು. ವಿಚಾರವನ್ನು ಮಾಡಿ ಜ್ಞಾನವನ್ನು ಪಡೆದು ಕರ್ಮವನ್ನು ಕೂಡ ಮಾಡಬೇಕು. ಇದು ವೇದೋ ನಿತ್ಯಮಧೀಯತಾಂ ತದುದಿತಂ ಕರ್ಮಸ್ವನುಷ್ಠೀಯತಾಂ ಎಂದು ಹೇಳುವಂತಹ ಶಂಕರ ಭಗವತ್ಪಾದರಿಗೆ ಸಮ್ಮತವೇ. ಆದರೆ
ಪರಮ ಪುರುಷಾರ್ಥವಾದಂತಹ ಮೋಕ್ಷಕ್ಕೆ ಆತ್ಮೈಕ್ಯ ಜ್ಞಾನ ಮಾತ್ರ ಸಾಧನ. ಈ ಜ್ಞಾನವನ್ನ ಪಡೆಯಲಿಕ್ಕೆ ಯಾವುದಾದ್ರೂ ನ್ಯಾಯಗಳು ಅಥವಾ ಬೇರೆ ಬೇರೆ ಪ್ರಕ್ರಿಯೆಗಳು ಅನುಕೂಲವಾಗಿದ್ದರೆ ಅದನ್ನು ತೆಗೆದುಕೊಳ್ಬೇಕು. ಆದರೆ ಕೊನೆಯಲ್ಲಿ ವೇದಾಂತ ವಾಕ್ಯಗಳು ಮಾತ್ರ ಈ ತತ್ವಜ್ಞಾನವನ್ನು ಹುಟ್ಟಿಸಲಿಕ್ಕೆ ಸಾಧ್ಯ. ಅದರಿಂದಲೇ ಮೋಕ್ಷ. ಇದು ನಾನು ಸಂಸ್ಕೃತದಲ್ಲಿ ಹೇಳಿದ ವಿಷಯದ ಕನ್ನಡದ ಸಾರವಾಗಿದೆ. ಈ ಒಂದು ವಿಶಿಷ್ಟವಾದಂತಹ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಈ ಆಹ್ವಾನವನ್ನು ನೀಡಿ ಒಂದು ಶಾಸ್ತ್ರೀಯ ವಿಚಾರವನ್ನ ನಡೆಸಿಕೊಡಲಿಕ್ಕೆ, ಇಲ್ಲಿ ಪ್ರಸ್ತುತಪಡಿಸಲಿಕ್ಕೆ ಅವಕಾಶ ಕೊಟ್ಟಂತಹ ಈ ಇಂಡಿಕಾ ಸಂಸ್ಥೆಗೂ ಹಾಗೂ ಈ ಸಂಸ್ಥೆಯ ಒಂದು ಮುಖ್ಯ ಕಾರ್ಯವನ್ನು ನಿರ್ವಹಿಸುತ್ತಿರುವಂತಹ ನಿತಿನ್ ಶ್ರೀಧರ್ ಅವರಿಗೂ ಹಾಗೂ ಎಲ್ಲ ಅದರ ಸಹಕಾರಿಗಳಾಗಿ ಸದಸ್ಯರಾಗಿ ಕೆಲಸ ಮಾಡುತ್ತಿರುವವರಿಗೂ ನನ್ನ ಅಭಿನಂದನೆಗಳು, ಪ್ರಣಾಮಗಳು, ನಮಸ್ಕಾರ. Thank you, Acharya, for a wonderful and very systematic presentation on a very important topic. I request Dr. Shivasenani ji to give an English summary of the talk. Namasabhaye, Sri Ganesh, Ishwar, Bhat Namaha. Now I proceed to get the English translation. It started with salutations to his lineage of gurus, Jagat Guru Sri Bharati Tirtha Swamiji and Sri Vidhusekara Bharati Swamiji. The topic is the suitability and limitations of Mīmāṃsa in interpretation of Vedānta. Mīmāṃsa is Pujita Vicharaha, that is, discussion of something which is revered, which is well respected. The tools of Mīmāṃsa are useful in Vedānta as well, and during the talk, Mīmāṃsa means Pūrvamīmāṃsa, just like Mala means Pushpamala, unless even if you don't specify it. Some of the commonalities are the Svatapramanyam of Veda, that is, Veda stands as a pramana on its own. It does not need anything else to support it being a valid pramana. This is common to both Mīmāṃsa and Vedānta. Apaurushayatva Veda is common, but there are nuances and differences in the sense that since Mīmāṃsa does not accept creation, there is no need for an Ishwara to create the world and to create a Veda at the beginning. Whereas Vedānta takes that the world is created repeatedly, and therefore Ishwara recreates the Veda upon every creation. But otherwise, both schools agree that Veda is apaurushaya, that means not written by any human. See, Ṣaḍdarśa Nityatvam is also agreeable to both schools. What Ṣaḍdarśa Nityatvam means is that Shabda, word, Artha, meaning, and the relationship, their sambandha, all the three are eternal. They are not changed. Nobody creates a dictionary kind of thing that this means that. So this is always there. That's the meaning of this Ṣaḍdarśa Nityatvam. Similarly, pramanas are common. In fact, Bhattaji elaborated the Autpattika Sutra, but this is not really valid in a summary, so I'm skipping it. Various pramanas are common, including Abhava. And the importance of Veda, the words used by him were Vedasya Sarvatmana Pramanyam. That means compared to Sankhya, Nyaya, etc., where the ultimate principle is derived from reasoning, in these schools, the highest principle, whether it is Yajna, Dharma or Brahman, is derived from Veda alone. That's the meaning that Veda is a pramana in its entirety. You don't pick and choose there. And then a few Nyayas are also common. Some Prameyas are also common. Prameya is the thing to be known. As an example, the question was posed, Kaha Shabdaha, what is a word? Then various answers are possible. For a Nyaya, it is an impermanent thing, Krutakatvat. But for a Vaiyakarana, Shabda means Pota. But to both Mīmāṃsakas and Vedantis, this Pota is a unnecessary kalpana, unnecessary creation. Varnavada alone will suffice. Therefore, Shankaracharya quotes Varna eva Shabdaha iti Bhagavan Upavarshaha in the Devatadikaranam. This has been given where it is shown that there is agreement between the two schools on what the nature of certain things like Shabda are. Then two Nyayas were described in some detail, the Apachcheda Nyayaha and Phalavat Sannidho Aphalam Tadangam. Apachcheda Nyayaha is about a particular yajna in which particular ritviks, if their clothing is disturbed, certain prayashchittas or repentance is ordained.
and the two prayashchittas differ in their severity for the Udgata and the Pratiharta. This is taken to mean in simple languages parasya prabalyam. The same text ordains two different things, then the latter is what will prevail. And we see that this is used in Vedanta in the course of establishing the mithyatva of the prapancha. Right? This has been explained by Acharya in very simple words using the Rajya Sarpa Bhranti, that initial conception, if it is that of an error, the later conception, when the error is removed, that what you see is only a rope and not a snake, then the later thought, the later idea, parasya prabalyam, will always overpower the earlier mistaken identity that the rope was a snake. So this is how it was used in it is used in Vedanta. Similarly, when it comes to phalavat sannidho apalam tadangam, what this means is when there is a main thing and subordinate things, the result of the main thing alone will be there. All the subordinates will have the same result or the same purpose, phala, as the main one. Here, Srushti Krama is given as an example, where we have Brahma as the original creator, from where Akasha is there, from Akasha Vayu is there, etc. In this, we have up to Purusha, a long chain, but the main entity here is Brahman. And if we have the jnana of Brahma, we get liberation. There is no separate jnana by knowing about Akasha or Vayu or Purusha or Anna or Aushadhi. So this is another nyaya which is used. Then we also have the difference between Shruti and Smriti, where Smriti is also taken as a pramana as long as it does not oppose anything stated in the Shruti. This again is acceptable to the Vedanti and is directly taken from Mīmāṃsa. Having laid out all these things, the limitations were given. The limitations are mainly about the Upanishad Vakyas. These are treated as Arthavada by Mīmāṃsakas because there is no karma which is Vihita. For Mīmāṃsaka, a Vidhi is there which enjoins some action. But since there is no action enjoined in this, Brahma is a Siddha Vastu, right? You don't do anything, it's already there. But Vedantis don't agree with that. And Shankaracharya shows with great reasoning, using the Nyayas of Mīmāṃsa itself, how it is a Vidhivakya that we need to study Veda and we need to understand Brahman, and establishes Brahmajnana as the path to liberation. Unlike Mīmāṃsakas, for whom various things like Karmajnana Samuchaya are there as a path to liberation. Sir, I hope I made justice to your talk. Thank you. Dhanyavada. Thank you, Dr. Shivsenani-ji, for the summary. And thank you again, Dr. Ganesh Bhat-ji, for this very enlightening session. Thank you very much.